अथ श्रीविष्णु शतनाम स्तोत्रम् ॐ नमो भगवते वासुदेवाय नमः वासुदेवं ऋषिकेशं वामनं जलसाहिनं जनार्दनं हरिं कृष्णं श्रीवक्षं गरुडध्वजं वाराहं पुण्डरीकाक्षं नृसिहं नरकान्तिकम् अव्यक्तं शाश्वतं विष्णुम् अनन्तं अजमव्ययम् नारायणं गदाध्यक्षम् गोविन्दं कीर्तिभाजनं गोवर्धनोद्धरं देवं भूधरं भुवनेश्वरं वेत्तारं यज्ञपुरुषं यगन यज्ञेशं यज्ञवाहनं यगन चक्रपाणिं गदापाणिम् शङ्खपाणिं नरोत्तमम् वैकुण्ठं दुष्टदमनम् उगर्भं पितवाससं त्रिविक्रमं त्रिकालग्नं त्रिमूर्तिं नन्दकेश्वरम् रामं रामं हयग्रीवम् भीमं रौद्रं भवोद्भवम् श्रीपतिं श्रीधरं श्रीशं मङ्गलं मङ्गलायुधम् दामोदरं दमोपेतं केशवं केशिसुदनं वरेण्यं वरदं विष्णुम् आनन्दं वासुदेवजम् हिरण्यरेतसंदितं पुराणं पुरुषोत्तमं सकलं निष्कलं शुद्धं निर्गुणं गुणशाश्वतम् हिरण्यतनुसङ्काशं सूर्यायुतसमप् प्रभं मेघश्यामं चतुर्बाहुं कुशलं कमलेक्षणं ज्योतिरूपमरूपं च स्वरूपं रूपसंस्थितम् सर्वज्ञं सर्वरूपस्थं सर्वेशं सर्वतोमुखम् ज्ञानं कूटस्थमचलं ज्ञानद्दं परमं प्रभुं योगी, सं योगी संयोगरूपिणम् ईश्वरं सर्वभूतानां वन्दे भूतमयं प्रभुम् इति नामशतं दिव्यं वैष्णवं खलु पापहम् व्यासेन कथितं पूर्वं सर्वपापप्रणाशनं यः पठेत् प्रातरुत्थाय स वैष्णवो नरः सर्वपापविशुधात्मा विष्णुसायुजमाप्नुयात् चन्द्रायणसहस्राणि कन्यादानशतानि च गवां लक्षसहस्राणि मुक्तिभागि भवेन्नरः अश्वमेधायुतं पुण्यम् फलं प्राप्नोति मानवः इति श्रीविष्णुपुराणे श्रीविष्णु अष्टोत्तरशतनां स्तोत्रम् ॐ नमो भगवते वासुदेवाय नमः